यामभ्यो अस्मान् स्वस्तिरणे दुर्गाणि विश्वाः ओष्ठवृत्ते भगवान् मुम्बे भवादोगाय धनयाय संयोः विश्वानिनो दुर्गाय वेदस्सिन्धन्नामानि वर्षे अग्ने अद्रिवन्मनसागुणानोऽस्माकं भवति विदातनूना प्रदनाय जगं सामानं कम्पेकं कुमेव परमात्मसावे अनपरिणदि दुर्गाणि विश्वानापे मदन्तं दुरिदात्यग्ने रत्नोटिकमीढ्यो अद्वैतदनाक्तो दानव्यर्थदक्षे स्वांचाग्ने नमं विप्रेस्वामिन्दसोभगमाविदस्व गोविर्जुष्टमिदो अनिषग्दन्तवेन्द्रविष्ण रणसञ्चरेमा नागस्य पृष्ठं विजम्मदानो विष्णमिल्लोक यमाजयन्तां कात्यायनाय विद्महे धन्यगुहाय धीमहि तन्नो दुर्गे प्रचोदयात् ॐ तात्रेव्यक्षता गते पुरुद्रा देव्या मम जननीः आदिश्वजोदिता पूर्वप्रा अमत्या निवतो देव्यो उत्पदाः ज्योतिषापादते तमाः निरस्मसाः नमस्कृतोषसो देव्या इति अपेदुहासते तमाः तानो अद्ययस्याः वयं विधेयामन्न विक्ष्महे वृक्षेण वा सतिं वजाः निग्रामासो अभिक्षत निबध्वन्तो निभक्षिणाः